श्री पांडुरंग सुप्रभातम। उत्तिष्ठ पांडुरंगेश उत्तिष्ठ रुक्मिणी प्रिय, उत्तिष्ठ तिष्ठ सर्वेश त्रैलोक्यं मंगलं कुरु। उत्तिष्ठ तिष्ठ गोविंद नंदानंद विवर्धन, उत्तिष्ठ पंढरीनाथ भक्त कार्यं समाचर। मातः पयोधितनय जगदादिभूते, ब्रह्मादिदेव जननी श्रितदुःखहन्त्री, श्रीकृष्णनाथ पदपङ्कजदास्यनिष्ठे, श्रीपाण्डुरङ्गदयिते तव सुप्रभातम्। सौन्दर्यमाधव कृपादिगुणालये च, मातः स्वभक्तजनकल्पलते प्रसन्ने, श्रीरुक्मिणीति विदिते हरिलग्नचित्ते, श्रीपाण्डुरङ्गदयिते तव सुप्रभातम्। विघ्नेश सूर्य शिवशक्तिधनाधिपेश, वागीश वायुविबुधेश मरुद्गणाद्याः, त्वद्वारिबद्धकरसम्पुटतः पठन्ति, श्रीपण्ढरीपुरपते तव सुप्रभातम्। नारायणाङ्घ्रिसरसिरुहजासुनीला, गोदावरी शरयुभीमसमुद्भवाङ्गा, नद्यः प्रसन्नसलिला जगतुः प्रभाते, श्रीपण्ढरीपुरपते तव सुप्रभातम्। प्रह्लाद नारद शुकार्जुन पुण्डरीक, व्यासाम्बरीष बलिशौनक भीष्ममुख्या, त्वत्पादपद्ममकरन्दरसानुसक्ता, श्रीपण्ढरीपुरपते तव सुप्रभातम्। कूजन्ति कोकिलमिषेण मुदात्र सिद्धा, नृत्यच्छिखण्डिमीशतमुदमावहन्ति, गुञ्जारवेण मधुपापदपङ्कजरक्ता, श्रीपण्ढरीपुरपते तव सुप्रभातम्। त्वद्याम्यपार्श्वगतगोपीगणाङ्गनस्था, गाढानुरागभरतोबतमुक्तकेशी, सस्थिताश्च मृदुकेशी शुकाः पठन्ति, श्रीपण्ढरीपुरपते तव सुप्रभातम्। त्वत्सङ्गिसङ्गिजनसङ्गमनीषया च, त्वत्पादधूलिकणमज्जनलब्धुकामाः, देवास्त्वदत्र नगरे तृणलोषदेहा, श्रीपण्ढरीपुरपते तव सुप्रभातम्। वायुविघ्नशक्रविधिशङ्करसोममुख्या, देवाससिद्धऋषिकिन्नरबन्दिमुख्यैः, त्वत्क्षेत्रवाससमुपासनलालसा वै, श्रीपण्ढरीपुरपते तव सुप्रभातम्। सौवर्णपद्मकरवीरसुपारिजाताः, खर्चूरच्युतबदरीसुकपित्थवृक्षाः, त्वां स्वीयपुष्पफलसंवृत उवजन्ति, श्रीपण्ढरीपुरपते तव सुप्रभातम्। यस्याङ्घ्रिकञ्जयुगः सम्भवसि धूपान्, पुष्टान् विलोकविबुधालशन्ति, मर्त्ये जनुर्निरतिशायि सुखतिहेतु, श्रीपण्ढरीपुरपते तव सुप्रभातम्। पित्रोश्च सेवनरतं निजभक्तवर्यं, श्रीपुण्डरीकमनघं शुभकृत्तमं तं, पुष्पावरैर्वससि देव सदास्य भूमौ, श्रीपण्ढरीपुरपते तव सुप्रभातम्। माण्डवकण्वरिभुशङ्खमृकण्डसूनु, व्यासात्रिकश्यपवसिष्ठपराशराद्याः, क्षेत्रप्रदाक्षिणकराः प्रवदन्त्युषायां, श्रीपण्ढरीपुरपते तव सुप्रभातम्। त्वन्मन्दिरस्थशिखराग्रनिरीक्षणेन, तत्प्राप्तवारिनिकरेषु सुमज्जनेन, प्राप्ताः कृतार्थपदवीस्तव मुज्जगन्ति, श्रीपण्ढरीपुरपते तव सुप्रभातम्। पद्मं च कुण्डलमथापि च चन्द्रभागा, तीर्थानि पापहरणानि सुपुण्यदानि। त्वत्क्षेत्रभूमिमधिगम्य रटन्ति कल्ये श्रीपण्ढरीपुरपते तव सुप्रभातम्। श्रीनारदः सरसि सम्भवजातजाया दुर्गा च विश्वजननी भुवनेश्वरी च त्वद्वारदेशमधिकृत्य पठन्त्युषस्सु श्रीपण्ढरीपुरपते तव सुप्रभातम्। श्रीपाण्डुरङ्गहरवन्द्यत्रिदष्ट्रघातिन् श्रीपण्ढरीकमुनिवर्यवरप्रदायिन् श्रीरुक्मिणीशबलदेवसुपूजिताङ्घ्रे श्रीपण्ढरीपुरपते तव सुप्रभातम्। मन्दातिमन्दमतिपापरताल्पचेत संसारसागरसमुद्धरणावतीर्ण मायापते यदुपते जगदेकबन्धो श्रीपण्ढरीपुरपते तव सुप्रभातम्। श्रीपाण्डुरङ्गनिक्लेशधनुर्धरोऽसि क्षेत्रं धनुः शरवरस्तव चन्द्रभागा लक्ष्यं समस्तशमलं निजबोधनाशं श्रीपण्ढरीपुरपते तव सुप्रभातम्। उत्कर्षिणी च विमला च क्रियाथ ज्ञाना योगा तथा वितथतानुग्रहेशना च प्रौहीति शक्तिनवकं गिरति स्तवं ते श्रीपण्ढरीपुरपते तव सुप्रभातम्। श्रीपुण्डरीकमुदिदत्तमृदासने ते पादारविन्दयुगलं सममेव नाथ नासाग्रदृष्टिकटिहस्ततया स्थितोऽसि श्रीपण्ढरीपुरपते तव सुप्रभातम्। श्रीवत्ससन्मकरकुण्डलकौस्तुभाश्च पीताम्बरं तुलसीदामदरोऽथ पद्मम् एतानि भूषवराणि तवाश्रितानि श्रीपण्ढरीपुरपते तव सुप्रभातम्। आषाढकार्तिकसिते तव देवयात्रा चैकादशी व्रतमलं हरिनामदोष ऐतः प्रसिद्धसि सदा भगवन् स्वभक्तान् श्रीपण्ढरीपुरपते तव सुप्रभातम्। निर्माणरक्षणविनाशकरोऽस्यथापि कर्तृत्वभावरहितोऽसि सदा व्ययोऽसि श्रीरामकृष्णनरसिंहकृतावतार श्रीपण्ढरीपुरपते तव सुप्रभातम्। श्रीपौण्डरीकनगरं किल चन्द्रभागा श्रीविष्णुपादसुषमापुलिनं च नद्या एतत्त्वदीयवसते शुभनामशेयं श्रीपण्ढरीपुरपते तव सुप्रभातम्। ज्ञानेशनाथ जगमित्र तुका निरोबा नामाजनी सखुमिरादि समस्त सन्तः श्रीविठ्ठलेश तव पादयुगं प्रपन्ना श्रीपण्ढरीपुरपते तव सुप्रभातम्। अस्मत्कुलाग्रजननास्तव भक्तवर्या गुण्डाख्य सद्गुरुवराश्च तदीयवंशाः सर्वे प्रभातसमये प्रपठन्ति नित्यं श्रीपण्ढरीपुरपते तव सुप्रभातम्। श्रीपण्ढरीपुरपते सुप्रभातम्। ये श्रद्धया प्रतिदिनं मुनजाः पठन्ति ते पाण्डुरङ्गकृपया हरिपादपद्मा भक्ति समाप्य निजबोधयुता भवन्तु। तव विठ्ठल दसोऽहं चन्द्रशेखर नाम भाक सुप्रभातस्तवं भक्त्या त्वत्कृपार्थं समर्पये। श्री चंद्रशेखर महाराज देगलूरकर विरचितं श्री पांडुरंग सुप्रभातं संपूर्णम्।